कथायुर्दन्तोः आदितिर्भ्यो आदितिरं तादिश्यमादितिर्मा स पिता स पुत्रः विश्वे एवा आदितिः पञ्चजना आदितिर्यातमादितिर्यानितमम् तं पत्नीभिरनुगशेम देवा पुत्रे भ्रात्रे विरुत्वा हिरण्ये नाकं गृहाणः सुकृतस्य लोके तृतीये दृष्टे अधिरोचने जीवः आयुषं वत्सरायस्मोखमोदितम् इदगं हिरण्यं वत्सचित्राय विशसाधुलम् यौः शान्तिरन्तरिक्ष शान्तिः पृथिवी शान्तिरापः शान्तिरोषधयः शान्तिः वनस्पतयः शान्तिर्विश्वे देवाः शान्ति ब्रह्म शान्तिः सर्वगं शान्तिः शान्तिरेव शान्तिः सामा शान्तिरेव यतो यतः समीहसे ततो नो अवयन् कुरु शन्नः करो प्रयाभ्यो भयन्नः पशुभ्यः ॐ कर्पूरगौरं करुणावतारं संसारसारं इन्द्रहारं सदा वसन्तं हृदयारविन्दे भवं भवानी सहितं नमामि नमामि शमीशान निर्वाणरूपं व्योमव्यापकम्